भविष्यपुराणम् उत्तरपर्व 49+100तमोऽध्यायः। ब्राह्मण शुश्रूषा विधिवर्णनम्। श्रीकृष्ण उवाच। ब्राह्मणा दैवतं भूमौ ब्राह्मणा दिवि दैवतं ब्राह्मणेभ्यः परं नास्ति भूतं जगत्त्रये। अदेवं दैवतं कुर्युर्देवमदैवतं ब्राह्मणा हि महाभागाः पूज्यन्ते सततं द्विजाः। ब्राह्मणेभ्यः समुत्पन्ना देवा पूर्वमिति स्मृतिः। ब्राह्मणेभ्यो जगत्सर्वं तस्मात् पूज्यतमाद्विजाः। येषामश्नन्ति वक्त्रेण देवता पितरस्तथा ऋषयश्च तथा नागाः किं भूतमधिकं ततः। यदैव मनोजो भक्त्या ब्राह्मणेभ्यः प्रयच्छति तदैवाप्नोति धर्मज्ञे बहुजन्मनि जन्मनि। तालवृन्तानीलेनैव श्रान्तसंवाहनेन च उत्सादनेन गात्राणां तथा व्यञ्जनकर्मणा। पादशौच प्रदानेन पादयो सेचनेन च परिचर्य यथा कामम् एकेनैव द्विजोत्तमा। अनष्ट्वापि समाप्नोति स्वर्गलोकं च शाश्वतम्। ब्राह्मणानां शुभं कृत्वा न कलोके महीयते। यद्ब्राह्मणास्तुष्टिमन्तो वदन्ति प्रत्यक्षदेवेषु परोक्षदेवाः तद्वै शुभं तस्य नरस्य नूनं भवेदतस्मान् सततं निषेवेत् भवेदतस्तान् सततं निषेवेत्। इति श्री भविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे ब्राह्मण शुश्रूषा विधिवर्णनं नामैकोनपञ्चाशदुत्तरशततमोऽध्यायः।